नमः शिवाय। तीक्ष्ण दंष्ट काल भैरवाष्टकम्। यम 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 यक्षरूपं दशदिशि विदितं भूमिकम्पायमानम् सं सं संहारमूर्तिं शिरमुकुटजटाशेखरं चंद्रबिंबं दम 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 दीर्घकायं विकृतनखमुखं चोर्ध्वरोमं करालं पं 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 पापनाशं प्रणमत सततं भैरवं क्षेत्रपालम् रं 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 रक्तवर्णं कटिकटिततनुं तीक्ष्णदंष्ट्राकरालम् घं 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 घोष घोषं खक खक घटितं खर्जरं घोरनादम् कं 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 कालपासं धृक धृक धृकितं ज्वालितं कामदाहम् तं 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 दिव्यदेहं प्रणमत सततं भैरवं क्षेत्रपालम् लं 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 वदन्तं लललललितं दीर्घजिह्वाकरालम् धुं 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 धूम्रवर्णं स्फुटविकटमुखं भास्करं भीमरूपम् रुं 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 रुन्दमालं रवितमनियतं ताम्रनेत्रं करालम् नं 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 नग्नभूषं प्रणमत सततं भैरवं क्षेत्रपालम् वं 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 वायुवेगं नतजनसदयं ब्रह्मसारं परन्तम् खं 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 खड्गहस्तं त्रिभुवनविलयं भास्करं भीमरूपम् चं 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 चलित्वा चल चल चलिताच्छालितं भूमिचक्रम् मं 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 मायिरूपं प्रणमत सततं भैरवं क्षेत्रपालम् सं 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 शङ्खहस्तं शशिकरधवलं मोक्षसम्पूर्णतेजम् मं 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 महान्तं कुलमकुलकुलं मन्त्रगुप्तं सुनित्यम् यं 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 भूतनाथं किलिकिलिकिलितं बालकेलिप्रधानम् अं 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 अन्तरिक्षं प्रणमत सततं भैरवं क्षेत्रपालम् खं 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 खड्गभेदं विषममृतमयं कालकालं करालम् क्षं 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 क्षिप्रवेगं दह दह दहनं तप्तसन्दीप्यमानम् हौं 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 कारनादं प्रकटितगहनं गर्जितैर्भूमिकम्पम् वं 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 वाललीलं प्रणमत सततं भैरवं क्षेत्रपालम् सं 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 सिद्धियोगं सकलगुणमखं देवदेवं प्रसन्नं पं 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 पद्मनाभं हरिहरमयनं चन्द्रसूर्याग्निनेत्रम् ऐं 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 ऐश्वर्यनाथं सततभयहरं पूर्वदेवस्वरूपम् रौं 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 रौद्ररूपं प्रणमत सततं भैरवं क्षेत्रपालम् हं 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 हंसयानं हसितकलहकं मुक्तयोगाट्टहासम् धं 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 नेत्ररूपं शिरमुकुटजटाबन्धबन्धाग्रहस्तं टं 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 टंकारनादं त्रिदशलटलटं कामगर्वापहारम् भ्रुं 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 भूतनाथं प्रणमत सततं भैरवं क्षेत्रपालम् इत्येवं कामयुक्तं प्रपठति नियतं भैरवस्याष्टकं यो निर्विघ्नं दुःखनाशं सुरभयहरणं दाकिनी साकिनीनां निस्येद्धि व्याघ्रसर्पौ हुतवः सलिले राज्यशंसस्य शून्यं सर्वानश्यन्ति दूरं विपदयति भृशं चिन्तनाः सर्वसिद्धिं भैरवस्याष्टकमिदं षण्मासं यः पठेन्नरः स याति परमं स्थानं यत्र देवो महेश्वरः सिन्दूरारुणगात्रं च सर्वजन्मविनिर्मितं मुकुटाग्र्यधरं देवं भैरवं प्रणमाम्यहं नमो भूतनाथं नमो प्रेतनाथं नमः कालकालं नमः रुद्रमालं नमः कालिका प्रेमलोलं करालं नमो भैरवं काशिकाक्षेत्रपालम् इति तीक्ष्णदंष्ट्रकालभैरवाष्टकं सम्पूर्णम्। మా డివైన్ వీడియోస్ కనుక మీకు నచ్చినట్లయితే సబ్స్క్రైబ్ చేయండి, ఇంకా లైక్ షేర్ కామెంట్ కూడా చేయండి. థ్యాంక్ యూ.